ओम अथ चतुष्षष्टितमः सर्गः। सुग्रीवेणैव मुक्तस्तु हृष्टो दधिमुखः कपिः राघवं लक्ष्मणं चैव सुग्रीवं चाभ्यवादयत्। सप्रणम्य च सुग्रीवं राघवौ च महाबलौ वानरैः सहितः शूरैर्दिवमेवोत्पपातः। स यथैवागतः पूर्वं तथैव त्वरितं गतः। निपत्य गगनात् भूमौ तद्वनं प्रविवेशः। सप्रविष्टो मधुवनं ददर्श हरियूथपान् विमदानुत्थितान् सर्वान् मेहमानान् मधूदकं। सतानुपागमद्वीरौ बद्ध्वा करपुटाञ्जलिम् उवाच वचनं श्लक्ष्णमिदं हृष्टवदङ्गदं। सौम्यरोषो न कर्तव्यो यदेभिरभिवारितः। अज्ञानाद्रक्षिभिः क्रोधाद् भवन्तः प्रतिषेधिताः। युवराजस्त्वमीशश्च वनस्यास्य महाबल मौर्ख्यात् पूर्वं कृतो दोषस्तं भवान् क्षन्तुमर्हति। यथैव हि पिता ते भूत्पूर्वं हरिगणेश्वरः तथा त्वमपि सुग्रीवो नान्यस्तु हरिसत्तम। आख्यातं हि मया गत्वा पितृव्यस्य तवानघ। इहोपयानं सर्वेषामेतेषां वनचारिणां सत्त्वदागमनं श्रुत्वा सखैभिर्हरियूथपैः। प्रकृष्टो न तु रुष्टोऽसौ वनं श्रुत्वा प्रदर्शितं प्रकृष्टो मां पितृव्यस्ते सुग्रीवो वानरेश्वरः। शीघ्रं प्रेषय सर्वांस्तानिति होवाच पार्थिवः। श्रुत्वा दधिमुखस्यैतद्वचनं श्लक्ष्णमङ्गदः अब्रवीत्तान् हरिश्रेष्ठो वाक्यं वाक्यविशारदः। शङ्के श्रुतोऽयं वृत्तान्तो रामेण हरियूथपाः। तत्क्षमं नेहनस्थातुं कृते कार्ये परं तपाः। पीत्वा मधु यथा कामं विश्रान्ता वनचारिणः। किं शेषं गमनं तत्र सुग्रीवो यत्र मे गुरुः। सर्वे यथा मां वक्ष्यन्ति समेत्य हरियूथपाः। तथास्मि कर्ता कर्तव्ये भवद्भिः परवानहं। नाज्ञापयितुमीशोऽहं युवराजोऽस्मि यद्यपि अयुक्तं कृतकर्माणो यूयं दर्शयितुं मया। ब्रुवतश्चाङ्गदश्चैवं श्रुत्वा वचनमव्ययम् प्रहृष्टपरसो वाक्यमिदमूचुर्वनौकसः। एवं वक्षति को राजन् प्रभुः सन्वानरर्षभः। ऐश्वर्यमदमत्तो हि सर्वोऽहमिति मन्यते। तव चेदं सुसदृशं वाक्यं नान्यस्य कस्यचित्। सन्नतिर्हितवाक्यादिभविष्यच्छुभयोग्यतां सर्वे वयमपि प्राप्तास्तत्र गन्तुं कृतक्षणाः। स यत्र हरिवीराणां सुग्रीवः पतिरव्ययः। त्वया ह्यनुक्तैर्हरिभिर्नैव शक्यं पदात्पदं क्वचिद् गन्तुं हरिश्रेष्ठभ्रूमः सत्यमिदं तु ते। एवं तु वदतां तेषामङ्गदः प्रत्यभाषत। बाढं गच्छाम इत्युक्त्वा उत्पपातमहीतलान् उत्पतं तमनूत्पेतुः सर्वे ते हरियूथपाः। कृत्वाकाशं निराकाशं यन्त्रोत्क्षिप्ता इवाचलाः। तेऽम्बरं सखसोत्पत्य वेगवन्तः प्लवङ्गमाः। विनदन्तो महानादं घना वातेरिता यथा। अङ्गदेह्यननुप्राप्ते सुग्रीवो वानराधिपः उवाच शोकोपहतं रामं कमललोचनं। समाश्वासि हि भद्रं ते दृष्टा देवी न संशयः। नागन्तुमिह शक्यं तैरतीते समये हिनः। न मत्सकाशमागच्छेत् कृत्ये हि विनिपादिते। युवराजो महाबाहुः प्लवतां प्रवरोऽङ्गदः। यद्यप्यकृतकृत्यानामीदृशस्यादुपक्रमः भवेत् स दीनवदनो भ्रान्तविप्लुतमानसः। पितृपैतामहं चैतत्पूर्वं कैरभिरक्षितं न मे मधुवनं हन्यादहृष्टः प्लवगेश्वरः। कौसल्यासुप्रजा रामसमाश्वसिः सुव्रत। दृष्टा देवी न सन्देहो न चान्येन हनूमता। न ह्यन्यः कर्मणो हेतुः साधनेऽस्य हनूमतः। हनूमतिः सिद्धिश्च मतिश्च मतिसत्तम। व्यवसायश्च वीर्यं च सूर्ये तेजयिवद्ध्रुवं। जाम्बवान्यत्र नेता स्यादङ्गदश्च बलेश्वरः। हनुमांश्चाप्यधिष्ठाता न तस्य गतिरन्यथा। मा भूश्चिन्ता समायुक्तः सम्प्रत्यमितविक्रम। ततः किल किला शब्दं शुश्रावासन्नमम्बरे। हनुमत्कर्म तृप्तानां नर्दतां काननौकसां किष्किन्धामुपयातानां सिद्धिं कथयतामिव। ततः श्रुत्वा निनादं तं कपीनां कपिसत्तमः।
आयताञ्चितलाङ्गूलस्सोभवद्धृष्टमानसः आजग्मुस्तेऽपि हरयो रामदर्शनकाङ्क्षिणः अङ्गदं पुरतः कृत्वा हनूमन्तं च वानरम् तेऽङ्गदप्रमुखा वीराः प्रहृष्टाश्च मुदान्विताः निपेतुर्हरिराजस्य समीपे राघवस्य च हनुमांश्च महाबाहुः प्रणम्य शिरसा ततः नियतामक्षतां देवीं राघवायन्यवेदयत् निश्चितार्थस्ततस्तस्मिन् सुग्रीवः पवनात्मजे लक्ष्मणः प्रीतिमान् प्रीतं बहुमानादवैक्षत प्रीत्या च रममाणोऽथ राघवः परवीरः बहुमानेन महता हनुमन्तमवैक्षत ॐ इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे हनुमदाद्यागमनं नाम चतुष्षष्टितमः सर्गः ॐ